सर्वेषां पुनरपि स्वागतं। कलयतु कुशलं नः कोऽपि कारुण्यराशिः। काशी हिंदू विश्वविद्यालयेन सञ्चाल्यमाने स्वयमित्याख्ये पाठ्यक्रमे परमलघुमञ्जूषायाः विहङ्गवीक्षणम् इति विषये द्वितीयम् इदं व्याख्यानं। प्रथमसप्ताहस्य द्वितीयेऽस्मिन् व्याख्याने यथा अस्माभिः प्रतिश्रुतमासीत् यत् इतः पूर्वं स्फोटस्य प्रकाराः अस्माभिः उक्ताः। अग्रे मंगलाचरण अनन्तरं शक्तिनिरूपण अवसरे शक्तिनिरूपणात् प्राक् स्फोटस्य प्रकारः, ततः शब्दस्य प्रामाण्यं, शब्दप्रामाण्यानन्तरं शाब्दबोधस्य स्वरूपं, शाब्दबोधे कः कार्यकारणभावः इति उक्त्वा ततः परं शाब्दबोधे वृत्तिज्ञानं हेतुः इति कृत्वा वृत्तिः नाम वृत्तेः त्रैविध्यमुच्यते। तत्र वृत्तिः नाम का इति एतत् सर्वमपि अस्मिन् व्याख्याने अस्माभिः प्रस्तूयते। प्रधानाः इमे विषयाः अस्मिन् व्याख्याने सन्ति। वाक्यस्फोटस्य मुख्यत्वं, यतोहि इतः पूर्वं स्फोटस्य 8 प्रकाराः अस्माभिः प्रोक्ताः। तत्र 8 प्रकारेषु वाक्यस्फोटस्य प्राधान्यम् अस्मिन् शास्त्रे अङ्गीक्रियते इति कृत्वा वाक्यस्फोटस्य किं स्वरूपं, कीदृशं मुख्यत्वम् अस्ति इति अस्मिन् व्याख्याने वयम् अत्र उपस्थापयामः। तथैव प्रकृतिप्रत्ययोः काल्पनिकत्वं, वर्णपदस्फोटानां प्रसङ्गे यः प्रकृतिप्रत्ययविभागः कृतः तत्र प्रकृतेः स्वरूपं किं, प्रत्ययस्य किं स्वरूपम्, आचार्याः तत्र प्रकृतेः कल्पना कथं कृता, प्रत्ययस्य च कल्पना कथं कृता इति अस्मिन् व्याख्याने वयं विस्तरेण विचारयामः। ततः शब्दशास्त्रमिदम् इति कृत्वा शब्दस्य प्रामाण्यम् उच्यते। प्रमाकरणं प्रमाणम्, एवं च चतुर्षु प्रमाणेषु शब्दप्रमाणं प्रधानम् इति कृत्वा शब्दप्रामाण्यं कीदृशम् इति शब्दप्रमाणविषये अस्माभिः अस्मिन् व्याख्याने विचार्यते। ततः शब्दजन्यः यः बोधः सः शाब्दबोधः, शब्दस्य अयं शाब्दः, शाब्दजन्यः यः बोधः सः शाब्दबोधः। एवं च शाब्दबोधे कार्यकारणभावः कीदृशः, कथं शाब्दबोधः भवति, वाक्येषु कथं शाब्दबोधः भवति इति अस्य विषयेपि उदाहरणपुरस्सरं वयम् अत्र विचारं प्रकटयामः। ततः शाब्दबोधे वृत्तेः हेतुत्वं, शाब्दबोधे वृत्तिज्ञानं हेतुः इति अग्रे उच्यते। तत्र वृत्तेः हेतुत्वं कीदृशम् इति तदपि उदाहरणपुरस्सरं वयम् अत्र उपस्थापयामः। ततः वृत्तेः त्रैविध्यं, वृत्ति नाम पदपदार्थयोः सम्बन्धः एव वृत्तिः इति उच्यते। स च वृत्तिः त्रिविधा भवति अस्मिन् शास्त्रे, तद्विषयेपि अस्मिन् व्याख्याने वयम् अत्र विचारयामः। इत्थम् एते प्रधानतया विषयाः अस्माभिः विचार्यन्ते। तत्र 8 स्फोटेषु वाक्यस्फोटः प्रधानः, मुख्यः। वाक्यस्फोटः मुख्यः, तस्य लोके अर्थबोधकत्वात् तेनैव अर्थसमाप्तिश्च इति ग्रन्थकारः इत्थं पङ्क्तिः उद्धरति। वाक्यस्फोटः मुख्यः, तस्य लोके अर्थबोधकत्वात्, यतोहि लोके प्रकृत्या अथवा प्रत्ययेन अथवा एकेन पदेन अर्थबोधः न भवति, अपितु लोके तावत् वाक्येनैव सफलवाक्यार्थबोधो भवति इति कृत्वा वाक्यस्फोट एव मुख्यः इति अस्मिन् शास्त्रे प्रतिपाद्यते। एवं च वाक्यस्फोटः मुख्यः, तस्य लोके अर्थबोधकत्वात् तेनैव अर्थसमाप्तिः, ततः एव अर्थस्य समाप्तिः भवति, तथैव सफल अर्थस्य अवबोधः भवति। अतः तत्र न्यायभाष्यकारः अपि इत्थं ब्रूते, पदसमूहो वाक्यम् अर्थसमाप्तौ इति। पदानां समूहः वाक्यं, तद् अर्थसमाप्तौ वाक्यस्यैव प्राधान्यम् अस्ति, सफल अर्थसमाप्तौ वाक्यस्यैव प्राधान्यम् अस्ति इति न्यायभाष्यकाराणामपि अभिमतं। तच्च अभिमतम् अस्माकं वैयाकरणानाम् अपि निकाये प्रवर्तते। किमर्थं वाक्यस्फोटः अङ्गीकार्यः इति चेत् तत्र ग्रन्थकारः इत्थं विवृणोति, तत्र प्रतिवाक्यं संकेतग्रह असम्भवात् वाक्यान्वाख्यानस्य लघुपायेन अशक्यत्वाच्च कल्पनया पदानि प्रविभज्य
पदे प्रकृतिप्रत्ययभागान् प्रविभज्य कल्पिताभ्याम् अन्वयव्यतिरेकाभ्यां तत्तद् अर्थविभागं शास्त्रमात्रविषयं परिकल्पयन्ति स्म आचार्याः इति। नाम प्रतिवाक्यं संकेतग्रहः न भवति, सफलवाक्यार्थबोधः न भवति, सकलस्यापि वाक्यस्य वाक्यार्थबोधः समेषां न भवति इति कृत्वा लघुना उपायेन कथं वाक्यार्थबोधः स्यात् इति कृत्वा तत्र दीर्घकाये वाक्ये पुनः पदानि अपि परिकल्पितानि आचार्यैः, पदेषु अपि प्रकृतिप्रत्ययविभागोऽपि परिकल्पितः, एवं च सोपानक्रमेण आदौ प्रकृतिप्रत्यययोः अर्थबोधः, ततः प्रकृतिप्रत्ययद्वारा पदार्थबोधः, पदेन तावत् ततः वाक्यार्थबोधः इति अनेन क्रमेण बोधः भवति इति अस्माकं सम्प्रदायः। अतः प्रतिवाक्यं संकेतग्रहः असम्भवात् वाक्यान्वाख्यानस्य लघुपायेन अशक्यत्वाच्च, यतोहि वाक्यान्वाख्यानं लघुना उपायेन कर्तुं न शक्यते इति कृत्वा तत्र खण्डशः विभागं कृत्वा पदं ततः पदे पुनः प्रकृतिप्रत्ययः इति विभागं कृत्वा तेषाम् अर्थकल्पनां कृत्वा वाक्यान्वाख्यानं कुर्वन्ति आचार्याः। तत्र प्रकृति प्रत्यये च प्रकृतिः अपि कल्पिता वर्तते शास्त्रे, स्थाने अपि प्रत्ययोपि कल्पितः वर्तते, अर्थात् स्थाने अपि कल्पितः, तस्थाने यः आदेशः सोऽपि परिकल्पितः एव। स्थानिनः परिकल्पितत्वं कथम् इति चेत् स्पष्टतया आचार्यैः उक्तं यत् वर्तमाने लट् इति, वर्तमानकाले लट् भवति इति। एवं च लटः वर्तमानत्वम् आचार्याः स्वयमेव परिकल्पयन्ति, तत्र अनुशासनं किमपि नास्ति, आचार्याः स्वयमेव परिकल्पयन्ति, कल्पनां कुर्वन्ति यद् वर्तमानार्थे लट् इति प्रत्ययः भवति। एवं च लट् स्थानिनः यदि वर्तमानत्वं परिकल्पितं तर्हि स्थाने यः आदेशः अर्थात् लट् स्थाने यः तिवादेशः सोऽपि वर्तमानत्वं बोधयति इति कृत्वा स्थानिनः कल्पना यथा तथैव स्थाने आदेशस्यापि परिकल्पना आचार्यैः कृता वर्तते। अतः ग्रन्थकारः तत्र पंक्तिम् इत्थम् उद्धरति, स्थानिनः लादेशाः तिवादयः कल्पिता एव, स्थानिनां कल्पिता अर्थाः ऋषिभिः कण्ठरवेणैव उक्ता, यतोहि वर्तमाने लट् परोक्षे लिट् अनद्यतने लुट् इति कृत्वा अनद्यतनत्वम् इति लुटः कल्पनामात्रं, परोक्षत्वं लिटः कल्पनामात्रम् इति कृत्वा कण्ठरवेणैव स्वयम् आचार्यैः उक्तमस्ति इति कृत्वा स्थानिनः कल्पिताः सन्ति, ततः आदेशाः अपि यत्स्थानापन्नं तद्धर्मं लभते इति कृत्वा स्थानिनः कल्पिताः अर्थाः इति कृत्वा आदेशानामपि कल्पिताः अर्थाः भवन्ति। एवं च आदेशानां तु स्थान्यर्थविधानसमर्थस्यैव आदेशता इति न्यायेन कल्पितानां स्थानीनां यः अर्थः स एव अर्थः आदेशानामपि भवति इति कृत्वा अयं सर्वोऽपि प्रकारः प्रकृतिः प्रत्ययः अयं सर्वोऽपि प्रकारः कल्पित एव अस्मिन् शास्त्रे। वस्तुतः वाक्यमेव प्रधानं, वाक्यस्फोट एव प्रधान इति कृत्वा वाक्यस्फोटस्यैव प्राधान्यम् अङ्गीकुर्वन्ति। वाक्यस्फोटम् अवगन्तुम् एताः कल्पनाः आचार्यैः, पदकल्पना प्रकृतिप्रत्ययविभागकल्पना आचार्यैः कृता वर्तते। इदानीम् अस्मिन् शास्त्रे तावत् शब्दस्य प्रामाण्यम् अङ्गीक्रियते, न केवलम् अस्मिन् शास्त्रे अपितु शास्त्रान्तरेषु अपि प्रमाण विवेचनप्रसङ्गे शब्दप्रामाण्यस्य प्रामुख्यम् अस्ति इति कृत्वा तत्र शब्दस्य प्रामाण्यम् अङ्गीक्रियते। प्रमा नाम यथार्थज्ञानम्, एवं च प्रमाकरणं प्रमाणं, प्रमायाः यत् करणं यानि साधनानि तदत्र प्रमाणपदेन उच्यन्ते। कथं प्रमायाः साधनानि कीदृशानि इत्युक्ते तत्र सामान्यतया दर्शनेषु अथवा इतरेषु ग्रन्थेषु प्रत्यक्ष अनुमान उपमान शब्दभेदेन चतुर्धा प्रमाणम् अत्र परिकल्पयन्ति आचार्याः। तत्र गौतमेन न्यायसूत्रे तावत् प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति सूत्रमेव विरचयति गौतमः। इत्थञ्च प्रत्यक्षमपि एकं प्रमाणं,
अनुमानमपि एकं प्रमाणम्, उपमानमपि एकं प्रमाणं, शब्दः अपि अपरं प्रमाणं। तत्र प्रत्यक्ष अनुमान उपमान विषये अस्माकं न कापि तत्र चर्चा। वस्तुतः शब्दस्य प्रामाण्यं कुर्वद्भिः अस्माभिः तस्य शब्दस्य प्रामाण्यं कीदृशस्य शब्दस्य प्रामाण्यम् प्रामाण्यम् अंगीकार्यम् इति विषये उच्यते। यत् शब्दप्रमाणं नाम शब्दश्च आप्तोपदेशः। शब्दः नाम यथा कथञ्चित् शब्दः न प्रमाणपदवीम् अधिरोहति, अपि तु आप्तोपदेशरूपः यः शब्दः सः अत्र प्रमाणपदेन उच्यते। आप्तः नाम का इति चेत् तत्र स्वयं ग्रन्थकारः वदति, आप्तो नाम अनुभवेन वस्तुतत्त्वस्य कार्त्स्येन निश्चयवान् रागादिवशात् अपि नान्यथावादी यः सः इति चरके पतञ्जलिः। नाम आप्तः कः नाम ऋषिः कः नाम यः अनुभवेन वस्तुतत्त्वस्य कार्त्स्येन निश्चयवान्, स्व अनुभवेन यः सम्पूर्णस्य तत्त्वस्य अर्थम् अवगच्छति, कृत्स्नतया संपूर्णतया अर्थं यः निश्चिनोति स एव अत्र आप्तः इति उच्यते। रागादिवशादपि नान्यथावादी। ईर्ष्या राग मोह मद मात्सर्य इत्यादिभिः यः अन्यथा न वदति स एव अत्र आप्तपदेन उच्यते। एवं च आप्तानां यः उपदेशरूपः स एव शब्दः, तादृशानां शब्दानाम् एव प्रामाण्यम् अत्र शास्त्रे अङ्गीक्रियते। एवं च तादृशस्य शब्दस्य प्रामाण्यम् अत्र उच्यते। इदानीं शब्दस्य प्रामाण्यं यदि अस्ति तर्हि अस्मिन् शास्त्रे शब्दात् जायमानः बोधस्यैव प्रामाण्यम् उच्यते। एवं च शब्दात् जायमानः यः बोधः सः शाब्दबोधः इत्युच्यते। शब्दस्य अयं शाब्दः, शाब्दजन्यः बोधः शाब्दबोधः। इत्थञ्च शाब्दबोधः अत्र अस्मिन् शास्त्रे मूर्धन्यस्थानम् अधिरोहति। शाब्दबोधस्यैव प्रामाण्यम् अङ्गीक्रियते। तर्हि शाब्दबोधे कः हेतुः? शाब्दबोधः यदि कार्यं तर्हि तस्य कार्यस्य कारणमपि कारणेनापि भाव्यं। यतोहि कार्यस्य उत्पत्तौ कारणम् अवश्यं भवेदेव। विना कारणं कार्यं न सम्पद्यते, न उत्पद्यते इति कृत्वा कार्यकारणभावः तत्तद्दर्शनेषु प्रतिपाद्यते। एवं च शाब्दबोधः यदि कार्यं तर्हि शाब्दबोधस्य कार्ये किं कारणम् इति चेत् अत्र नागेशः इत्थं ग्रन्थे उद्धरति, तद्धर्मावच्छिन्नविषयकशाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्ननिरूपितवृत्तिविशिष्टज्ञानं हेतुः इति। तद्धर्म स च असौ धर्मः तद्धर्मः, तद्धर्मेण अवच्छिन्नः तद्धर्मावच्छिन्नः, तद्धर्मावच्छिन्नस्य विषयः तद्धर्मावच्छिन्नविषयक शाब्दबुद्धित्वावच्छिन्नं प्रति स च असौ धर्मः तद्धर्मः, तद्धर्मेण अवच्छिन्नः तद्धर्मावच्छिन्नः, तेन निरूपित तद्धर्मावच्छिन्न निरूपित वृत्तिविशिष्टज्ञानं हेतुः इति। एवं च यत्पदं ज्ञातव्यं तत्पदस्य वृत्तिज्ञानं, तत्र तत्पदस्य ज्ञाने तस्य वृत्तिज्ञानं हेतुः। वृत्तिः नाम का इति चेत्, वृत्ति नाम पदे अर्थे च विद्यमानः यः सम्बन्धः सैव वृत्तिः इति उच्यते अस्मिन् शास्त्रे। एवं च अस्य कार्यकारणभावस्य इत्थं समन्वयं कर्तुं शक्यते। यथा घटः दृष्टः, घटपदार्थः अवगन्तव्यः, तर्हि तस्य घटपदार्थस्य अवबोधे कथं कार्यकारणभावः इति चेत्, घटत्वधर्मावच्छिन्न घटविषयक शाब्दबुद्धित्वावच्छिन्नं प्रति घटत्वधर्मावच्छिन्न घटनिरूपितवृत्तिविशिष्टज्ञानं हेतुः भवति। घटत्वधर्मावच्छिन्न घटविषयक शाब्दबुद्धित्वावच्छिन्नं प्रति घटत्वधर्मावच्छिन्न घटनिरूपितवृत्तिविशिष्टज्ञानं हेतुः। एवं च वृत्तिः नाम का इति चेत्, वृत्ति नाम पदे अर्थे च विद्यमानः यः सम्बन्धः सैव अत्र वृत्तिपदार्थः इत्युच्यते। अतएव शाब्दबोधे वृत्तिज्ञानं हेतुः भवति इति कृत्वा अतः तत्र प्रमाणं प्रदर्शयति नागेशः, वृत्तिज्ञानमेव हेतुः भवति शाब्दबोधे इति कृत्वा
अतएव नागृहीतवृत्तिकस्य शाब्दबोधः। यः अगृहीत वृत्तिकः तस्य शाब्दबोधः, यः वृत्तिं न गृह्णाति, यः वृत्तिं न जानाति, पदे अर्थे विद्यमानः यः सम्बन्धः, तं सम्बन्धं यः न जानाति सः तस्य शाब्दबोधः न जायते। यथा उच्यते न हि गुड इत्युक्ते मधुरत्वं प्रकारतया गम्यते इति। इत्युक्ते इदानीं गुड इति गुडम् इति उच्यते। गुड इति कथनेन गुडकथनेन मधुरत्वं नावगम्यते, गुडकथनेन गुडत्वमेव अवगम्यते। यतोहि गुडत्वावगमने गुडत्ववृत्तिज्ञानं तत्र हेतुः, मधुरत्वज्ञाने गुडज्ञानं न हेतुः, गुडज्ञाने गुडत्वज्ञानं हेतुः भवति। एवं च गुडत्वधर्मावच्छिन्न गुडविषयकशाब्दबुद्धित्वावच्छिन्नं प्रति गुडत्वधर्मावच्छिन्न गुडनिरूपितवृत्तिविशिष्टज्ञानं हेतुः भवति। अतः तत्र मधुरत्वं नावगम्यते। यस्य पदस्य ययोः पदार्थयोः यथा वृत्ति तथैव अर्थावबोधः भवति इति कृत्वा अत्र मधुरत्वं नावगम्यते। गुडादिशब्देन गुडत्वजात्यवच्छिन्नो गुडपदवाच्य एव। गुडशब्दस्य अर्थः कीदृशः, गुडशब्दस्य अवबोधः कथं भवति इति चेत् गुडादिशब्देन गुडत्वजात्यवच्छिन्न गुडपदवाच्यः, गुडशब्दस्य अर्थः गुडत्वजात्यवच्छिन्न गुडपदवाच्यः इति अर्थः भवति इति कृत्वा मधुरत्वं तत्र नास्ति। मधुरत्वं तु अनुमानेन ज्ञातुं शक्यते। यतोहि गुडः कथं निर्मीयते इत्युक्ते इक्षुकाणां तत्र विकार एव भवति इति कृत्वा ऐक्षवत्वात् गुडस्य मधुरत्वम् अनुमानेन ज्ञातुं शक्यते। गुडपदेन मधुरत्वं तु न ज्ञायते। मधुरत्वं तु अनुमानसिद्धं भवति इति कृत्वा किमर्थं गुडपदेन मधुरत्वं नावगम्यते नाम तत्र शाब्दबोधे वृत्तिज्ञानं हेतुः भवति। एवं च गुडपदे गुडत्ववृत्ति अस्ति इति कृत्वा तत्र मधुरत्वं नावगम्यते। मधुरत्ववृत्तेः अभावात् तत्र गुडत्वज्ञानमेव भवति, मधुरत्वं तु नावगम्यते। इत्थञ्च शाब्दबोधे कार्यकारणभावः इत्थं प्रदर्श्यते। तत्र वृत्तिः का, यतोहि अत्र वृत्तिज्ञानं हेतुः इत्युच्यते। वृत्तिः का इति चेत् पदपदार्थयोः सम्बन्धविशेष एव वृत्तिः इति उच्यते। अर्थात् वैयाकरणसम्प्रदाये यद्यपि पदपदार्थयोः भेदः नाङ्गीक्रियते तथापि व्यावहारिकवेलायां पदपदार्थयोः पदेन कश्चन अर्थः उपस्थाप्यते इति कृत्वा पदे अर्थे च विद्यमानः यः सम्बन्धः सैव एकः शब्दः उच्चारितः, तस्मात् शब्दात् जायमानः कश्चन अर्थः, एवं च उच्चरितशब्दस्य बोध्यमान अर्थस्य अनयोः मध्ये यः सम्बन्धः स सम्बन्धः एव अत्र वृत्तिपदेन उच्यते। वृत्ति नाम पदपदार्थयोः सम्बन्धविशेषः इति व्याख्याकाराः इत्थं विवृणन्ते। सा च वृत्तिः अस्मिन् शास्त्रे त्रिधा उच्यते। सा च वृत्तिः त्रिधा उच्यते। अत्र यथा अस्माभिः प्रदर्श्यते शक्तिः लक्षणा व्यञ्जना इति। वृत्तिः त्रिधा। शक्तिः इति अलङ्कारादिशास्त्रेषु अभिधापदेन उच्यते। शक्तिः नाम यस्मात् पदात् यः बोधः साक्षात् जायते स एव अत्र शक्तिपदार्थः। अग्रे वयं यदा शक्तिनिरूपणं कुर्मः तत्र शक्तिपदार्थस्य शक्तिः का नाम शक्तिः, शक्तेः शक्तिपदार्थः कः इति विषये विस्तरेण वयं विचारयामः। सामान्यतया इदानीं यदि अवगच्छामः चेत् यस्मात् पदात् यः अर्थः साक्षात् अवगम्यते, साक्षात् अवबुध्यते सः शक्तिः इत्युच्यते। अपरा वृत्तिः भवति लक्षणावृत्तिः। लक्षणावृत्तिः नाम यदा अभिधा अथवा शक्तिः यत्र बाधिता भवति, शक्त्या यदा अवबोधः न भवति तदानीम् अपरा काचित् वृत्तिः जागर्ति, सा एव वृत्तिः अत्र लक्षणा इत्युच्यते। यत्र अभिधा बाधिता भवति तत्र लक्षणा वृत्तिः जागर्ति। अतः तत्र उच्यते अभिधया सह सम्बद्धा या वृत्ति सा वृत्ति लक्षणावृत्तिः इत्युच्यते। अतः अग्रे लक्षणविवरणप्रसङ्गे वयं वदामः
स्वशक्यसम्बन्धो लक्षणा इति। स्वनाम पदं तस्य शक्यः यः अर्थः तेन अर्थेन सम्बद्धा या वृत्ति सा वृत्ति लक्षणा इत्युच्यते। यथा एकम् उदाहरणम् अत्र वक्तुम् इच्छामि। गङ्गायां घोषः इति प्रसिद्धमिदम् उदाहरणं सर्वे जानन्ति एव। गङ्गायां घोषः इति कथनेन गङ्गा इति पदेन गङ्गा नदीप्रवाहः अवगम्यते, परन्तु नदीप्रवाहे घोषनामकः ग्रामः भवितुं नार्हति। यतोहि प्रवाहे कथञ्चिदपि ग्रामस्य अवस्थितिः भवितुं नार्हति इति कृत्वा गङ्गापदः तत्र बाधितः, शक्त्या बाधितः इति कृत्वा यदा बाधितः तदानीं गङ्गापदेन अपरः कश्चन अर्थः अनुमीयते। स च अर्थः गङ्गा इत्युक्तौ तीरे, गङ्गा नाम गङ्गातीरे इति उच्यते। गङ्गातीरे इति एवं च गङ्गापदात् यः तीरार्थबोधः स च तीरार्थबोधः एव लक्षणया एव जायते। यतोहि अभिधया अथवा शक्त्या गङ्गापदेन गङ्गा नदीप्रवाहः एव अवगम्यते, तत्र तीरार्थकत्वं गङ्गापदस्य नास्ति इति कृत्वा तत्र तीरार्थकत्वम् अवबोधयितुम् अपरा काचित् वृत्तिः जागर्ति, सा च वृत्तिः लक्षणा इति वृत्तिः। ततः परं व्यञ्जना वृत्ति काचित् अपरा वृत्तिः प्रवर्तते, यत्र व्यञ्जना वृत्तौ तावत् लक्षणा अस्माकं व्याकरणसम्प्रदाये व्यञ्जना वृत्तेः महत्त्वं दृश्यते। यतोहि स्फोटाभिव्यङ्ग्यः शब्दः इत्युच्यते इति कृत्वा व्यञ्जनावृत्तिः अपि अपरा काचित् वृत्तिः उच्यते। यथा गङ्गायां घोषः इति उच्यते चेत् गङ्गा शब्दस्य नदीप्रवाहः जलप्रवाहः इति शक्त्या अवबोधः, गङ्गापदेन गङ्गापदेन तीरार्थकत्वं यद् अवगम्यते स च लक्षणापदार्थः। गङ्गायां घोष इत्यत्र तत्र शीतत्वं पावनत्वं यद् अवगम्यते, गङ्गायां घोषः अस्ति नाम तस्मिन् ग्रामे शीतत्वं पावनत्वम् अपि भवितुम् अर्हति इति यया वृत्त्या अवगम्यते सा च वृत्तिः व्यञ्जनावृत्तिः इत्युच्यते। इत्थञ्च वृत्तेः त्रैविध्यम् आचार्यैः प्रतिपादितम् अस्ति, तदग्रे वयं विचारं कुर्मः। इदानीम् अस्मिन् व्याख्याने तावत् अस्माभिः वाक्यस्फोटस्य स्वरूपं किं, वाक्यस्फोटस्य प्राधान्यं कथंकारम् अवगम्यते, किमर्थं वाक्यस्फोटस्य प्राधान्यम् अंगीकार्यं, वाक्यस्फोट अवगन्तुं पदस्फोटस्य वर्णस्फोटस्य कथम् उपयोगिता तद्विषये, किञ्च शब्दस्य प्रामाण्यविषये। यतोहि प्रत्यक्षानुमान उपमानशब्दाः प्रमाणानि इति उक्त्वा गौतमः 4 प्रमाणानि प्रतिपादयति इति कृत्वा शब्दस्यापि प्रामाण्यमस्ति। एवं च शब्दप्रामाण्यस्य कीदृशं स्वरूपं, कस्य शब्दस्य प्रामाण्यम् अस्माभिः अङ्गीकार्यम् इति विषये अस्माभिः चर्चा विहिता। ततः परं शब्दात् जायमानः यः बोधः सः शाब्दबोधः, स च शाब्दबोधे कार्यकारणभावः अपि प्रकटितः। तद्धर्मावच्छिन्न शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपितवृत्तिविशिष्टज्ञानं हेतुः इति यः कार्यकारणभावः प्रकटितः स च कार्यकारणभावः, तस्मिन् कार्यकारणभावे वृत्तिज्ञानं हेतुः इति अस्माभिः प्रतिज्ञातं। तत्र वृत्तिः नाम पदपदार्थयोः सम्बन्धविशेषवृत्तिः भवति। सा च वृत्तिः अस्मिन् शास्त्रे त्रिधा शक्तिलक्षणा व्यञ्जनाभेदेन उच्यते। शक्तेः स्वरूपं सामान्यतया अस्माभिः उक्तं, लक्षणायाः अपि स्वरूपं किञ्चित् अस्माभिः सामान्यतया उक्तमेव, व्यञ्जनायाः अपि स्वरूपं किञ्चित् सामान्यतया उक्तम्। अग्रे विस्तरेण शक्तेः किं स्वरूपं, शक्तिविषये नैयायिकाः किम् आमनन्ति, मीमांसकाः किम् आमनन्ति, तत्र वैयाकरणानां किम् अभिमतं, लक्षणाविषयेपि लक्षणायाः किं स्वरूपम् अन्येषु शास्त्रेषु वर्तते, वैयाकरणः लक्षणाविषये किम् आमनन्ति, किं लक्षणायाः सत्ताम् अङ्गीकुर्वन्ति वा न वा, अथवा अन्य शक्तेः भेदरूपेण लक्षणायाः अपि अन्तर्भावः भवति इति विषये विस्तरेण चर्चा अग्रे भविष्यति। किञ्च व्यञ्जनायाः अपि स्वरूपं वयम् अग्रे
निरूपणवेलायां व्यञ्जनावृत्तेः अपि अपेक्षा वर्तते इति कृत्वा व्यञ्जनायाः अपि वृत्तित्वं वैयाकरणे कथङ्कारम् अङ्गीक्रियते इति विस्तरेण वयम् अस्मिन् विषये चर्चां वयं कुर्मः। एतावता द्वितीयमिदं व्याख्यानम् अत्रैव समाप्तिम् एते। प्रणामः।